श्रीमद् वाल्मीकि रामायणम् अरण्यकाण्डम् त्रिंशः सर्गः। रामेण सवीरवादमधिक्षिप्य करस्तरजिगांसया निरायुधोऽपि वृक्षमेव तदुपरि चिक्षेप। रामो वृक्षमुपर्येव विच्छिद्य श्रवद्रुचिर अभियान्तं करमुरसि शरार्षणेन जगान। करनिधनतुष्टा देवर्षयः सपुष्पवर्षं रामं तुष्टुवुः। लक्ष्मणेन सह गुगं मुखात्रिमृता सीता सानन्द राम परिषस्वजे। भित्वा तुतां गदां बाणै राघवो धर्मवत्सलः स्मयमान इदं वाक्यं संरब्धमिदमब्रवीत्। एतत्ते बलसर्वस्वं दर्शितं राक्षसाधमं शक्तिहीनतरो मत्तो वृथा त्वमुपगर्जसि। एषा बाणविनिर्भिन्ना गदा भूमितलं गता अभिधान प्रगलभस्य तव प्रत्यययाद् प्रत्ययघातिनी। यत्त्वयोक्तं विनष्टानामिदं अश्रुप्रमार्जिनम् प्रमार्जनं राक्षसानां करोमीति मिथ्या तदपि ते वचः। तीचस्य शत्रुशीलस्य मिथ्यावृत्तस्य रक्षसः प्राणानपहरिष्यामि गरुत्मानमृतं यथा। अद्य ते भिन्नकण्ठस्य पेनभृदुदभूषितं विदारितस्य मद्भानैर्महीपास्यति शोणितम्। पांसुरूषित सर्वांगः स्रस्थन्यस्त भुजद्वयः कप्स्यते कप्स्यसे गां समाश्लिप्य समाश्लिष्यद् दुर्लभां प्रमदामिव। प्रवृद्ध निद्रेशयिते त्वयि राक्षस पांसने भविष्यन्ति शरण्यानां शरण्यादण्डकायिमे। जनस्थाने हतस्थाने तव राक्षस मच्छरैः निर्भया विचरिष्यन्ति सर्वतो मुनयो वने। अद्य विप्रसरिष्यन्ति राक्षस्यो हतबान्धवाः बाष्पार्द्रवदनादीना भयाधन्य भयावहाः। अद्य शोकरसज्ञास्ता भविष्यन्ति निरार्थकाः। अनुरूपकुलः पत्न्यो यासां त्वं पतिरीदृशः। नृशंसशील क्षुद्रात्मन् नित्यं ब्राह्मणकण्टक। त्वत्कृते शङ्कितैरग्नौ मुनिभिः पात्यते हविः। तमेवभिसंरब्धं ब्रुवाणं राघवं वने। करो निर्भत्सयामास रोषात् करतरस्वरः। दृढं स्वलवलिप्तोऽसि भयेष्वपि च निर्भयः। वाप्यावाच्यं ततो हि त्वं मृत्योर्वश्यो न बुध्यसे। काकपाशपरिक्षिप्ता भवन्ति पुरुषा हि ये कार्याकार्यं न जानन्ति ते दिन्द्रियाः। एवमुक्त्वा ततो रामं संरुध्य भ्रुकुटिं ततः सददर्श महासालम् अविदूरे निशाचरः। रणे प्रहरणस्यार्थे सर्वतो ह्यवलोकयन् सतमुत्पाटयामास सन्दष्टदशनच्छदं। तं समुत्क्षिप्य बाहुभ्यां विनर्दित्वा महाबलः राममुद्दिश्य चिक्षेप हतस्त्वमिति चाब्रवीत्। तमापतन्तं बाणैः
गैश्चित्वा रामः प्रतापवान् रोषमाहारयत् तीव्रं निहन्तुं समरेखरम् जातकेतस्ततो रामो रोषरक्तान्तलोचनः निर्बिभेदसहस्रेण बाणानां समरेखरम् तस्य बाणान्तराद्रक्तं बहु शुश्रावफेनिलं गिरे प्रस्रवणस्येव धाराणां च परिस्रवः विकलस्य क्लुतो बाणैः खरो रामेण संयुगे मत्तो रुधिरगन्धेन तमेवाभ्यद्रु द्रवु द्रव दृप्तम् तपा तमापतन्तं संक्रुद्धं कृतास्त्रो रुधिराप्लुतम् अपार्सर्पाद्वित्रिपदं किञ्चित् वरितविक्रमः ततः पावकसङ्काशं वधाय समरे शरं खरस्य रामो जग्राह ब्रह्मदण्डमिवापरम् तद्दत्तं मगतवता असुरराजेन धीमता सन्धदे च स धर्मात्मा मुमोच च खरं प्रति स विमुक्तो महाबानो निर्घातसमनिस्वनः रामेण धनुरायम्य करस्योऽपि करस्योरसि चापतत् सपपातखरो भूमौ दह्यमानश्च राज्ञिना रुद्रेणेव विनिर्दग्धः श्वेतारण्ये यतान्धकः सवृत्र इव वज्रेण फेनेन नमुच्चिर्यत बलो वेन्द्राश निहतो निपपात हतः करः एतस्मिन्नन्तरे देवाश्चरणैः सह सङ्गताः धुन्दुभिश्च चापि निघ्नन्तः पुष्पवर्षं समन्ततः रामस्योपरि संहृष्टा ववर्षुर्विस्मितास्तदा अर्धाधिकमुहूर्तेन रामेण निशितैश्वरैः चतुर्दशसहस्राणि रक्षसां कामरूपिणां करदूषणमुख्यानां निहतानि महायुधे अहो बत महत्कर्म रामस्य विदितात्मनः अहो वीर्यमहो दार्ढ्यं विष्णोरिव हि दृश्यते इत्येवमुक्त्वा ते सर्वे ययुर्देवायतागतम् ततो राजर्षयः सर्वे सङ्गताः परमर्षयः सभाज्य मुदिता रामं सागस्त्या इदमब्रुवन् एतदर्थं महातेजा महेन्द्रः पाकशासनः शरभङ्गाश्रमं पुण्यम् आजगाम पुरन्दरः आनीतस्त्वमिमं देशम् उपायेन महर्षिभिः येषां वधार्थं शत्रूणां रक्षसां पापकर्मणां तदिदं नः कृतं कार्यं त्वया दशरथात्मज स्वधर्मं प्रचरिष्यन्ति दण्डकेषु महर्षयः एतस्मिन्नन्तरे वीरो लक्ष्मणः सह सीतया गिरिदुर्गाद्विनिष्क्रम्य संविवेशाश्रमे सुखी ततो रामस्तु विजयी पज्यमानो महर्षिभिः प्रविवेशाश्रमं वीरो लक्ष्मणेनाभिपूजितः तं दृष्ट्वा शत्रुहन्तारं महर्षीणां सुखावहम् बभूव दृष्टा वै देही भर्तारं परिषस्वजे मुदा परमया युक्ता दृष्ट्वा रक्षो गणान् हतान् रामं चैवाव्ययं दृष्ट्वा तुतोष जनकात्मजाम् ततस्तु तं राक्षससङ्गमर्दनं सम्पूज्यमानं मुदितैर्महात्मभा महाद्भाव महात्मा भव
पुनः परिष्वज्य मुदान्वितानना बभूव हृष्टा जनकात्मजा तदा। इत्याशे श्रीमद् रामायणे वाल्मीकीये आदिकाव्ये अरण्यकाण्डे त्रिंशः सर्गः।